जानकीगणशोकतत्तापहर्ता पराशरः वाग्मयः सदसद्रूपः कारणं प्रकृते परः भाग्यदो निर्मलो नेतः पुच्छलङ्का विदाहकः पुच्छबद्धो यातु दानो यातु दानरिपुप्रियः छायापहारि भूतेषु लोकेशः सद्गतिप्रदः प्लवङ्गमेश्वरक्रोधक्रोधसंरक्तलोचनः क्रोधहर्ता तापहर्ता भक्ताभयवरप्रदः भक्तानुकम्पी विश्वेश पुरहूतः पुरन्दरः अग्निर्विभानुसुर्भास्वान् यमो निरृतिरेव च वरुणो वायुगतिमान् वायुः कुबेर ईश्वरः रविश्चन्द्रकुजः सौम्यो गुरुः काव्यशनैश्चरः राहुः केतुर्मरुद्धाता धाता हर्ता समीरजः मशकीकृतदेवारैर्दैत्यारिन्मुत शूदनः कामः कामपालः कपिलो विश्वजीवनः भागीरथीपदाम्बोज सेतुबन्धविशारदः स्वाहा स्वदाह विकव्यं हव्यवाह प्रकाशकः स्वप्रकाशो महावीरो मधुरो मितविक्रमः उड्डीनोड्डीनगतिमान् सद्गतिपुरुषोत्तमा जगदात्मा जगद्योनिजगदन्तो ह्यनन्तरः विपात्मा निष्कलङ्कोदा महान् दहद हङ्कृतिः हरिः ओम्।